ஆச்சரிச்சண்டி. பக்தர்கள் எல்லாருமே தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ, ஸ்மரண பண்ணுங்கோ. உங்களுடைய ஆச்சாரியனை குலதேவதைய பிரார்த்தனை பண்ணுங்கோ. ஓம் அஸ்மத் குருப்யோ நமஹ. ஓம் அஸ்மத் பரமகுருப்யோ நமஹ. ஓம் அஸ்மத் பரமேஷ்டி குருப்யோ நமஹ. ஓம் அஸ்மத் சர்வகுருப்யோ நமஹ. வந்தே லக்ஷ்மீபதிம் தேவம் சங்கசக்கர கதாதரம் வித்யாமூர்த்திம் ஹயக்ரீவம் சப்தார்த்த ஞானலப்தயே அம்ருதாத்மா தமேகாபம் அம்ருதாஹரணம் விபும் ஸ்ரீ பாஞ்சராத்திர ஆகமாச்சாரியம் வந்தே வைகுண்டபூபதிம் சுக்லாம்பரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்னவதனம் த்யாயேத் சர்வவிக்னோபசாந்தயே. யஸ்யத்விரதவக்த்ராத்யாஹ பாரிஷத்யாஹ் பரஸ்ஸதம் விக்னம் நிக்னம் தி சததம் విశ్వక్సేనం తమాశ్రయే. భక్తాదులందరూ ప్రాణాయామాన్ని ఆచరించండి. భక్తர்கள் எல்லாருமே ప్రాణాయామத்தை பண்ணுங்கோ. సంకల్ప ముద్రలో కూర్చోండి. భక్తர்கள் எல்லாருமே సంకల్ప ముద్రలో వకాందుకోంగో. మీ యొక్క గోత్రములు, నామధేయ నక్షత్రము, మీ కుటుంబంలోని సభ్యుల యొక్క నామధేయ నక్షత్రము మనసులో ఒకసారి సంకల్పించండి. సంకల్ప విధానం తెలిసిన వారు సంకల్పాన్ని ఆచరించండి. సంకల్ప విధానం రాని వారు అమ్మవారిని, స్వామివారిని ప్రార్థన చేయండి. பக்தர்கள் எல்லாருமே உங்களுடைய கோத்திரம், நாமதேய நட்சத்திரம், குடும்பத்தில் எல்லாருடைய நாமதேய நட்சத்திரம் மனசுல ஒரு வாட்டி சங்கல்பத்தை பண்ணுங்கோ. சங்கல்ப விதானம் தெரிஞ்சவா சங்கல்பத்தை பண்ணுங்கோ. சங்கல்ப விதானம் தெரியாதவா தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ. சர்வேஷாம் பக்தஜனானாம் க்ஷேமஸ்தைரிய விஜய வீரிய அபய ஆயுராரோக்கிய ஐஸ்வர்ய அபிவிருத்தியர்த்தம் தர்மார்த்த காம்யமோக்ஷ சதுர்வித பலபுருஷார்த்த சித்தியர்த்தம் मनोवांचता फलसिद्ध्यर्थम राजद्वारे सर्वकार्य अनुकूलता सिद्ध्यर्थम आरोग्य दृढ़गात्र वज्र शरीराभिवृद्ध्यर्थम लोकक्षेमार्थम श्री पद्मावती श्रीनिवास कृपाकटाक्ष सिद्ध्यर्थम कल्याण महोत्सवम आचार्य मुखेन अद्य करिष्ये सर्वं श्री वेंकटेशार्पणमस्तु. गोविंदा.
पुनन्तुना पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयुवः गतवेद पवित्रवत् पवित्रेण पुनाहिमा शुक्रेण देवदीद्यते अग्ने कृत्वा क्रतु गृह्णो यत्ते पवित्रमर्चिषे अग्ने विदतमन्तरा ब्रह्मदेन पुनेमहे उभाभ्याम् देवसवितः पवित्रेण समेन च इदम् ब्रह्म पुनेमहे वैश्वदेवे पुनते देव्यागात् यस्य भक्वे स्तन्वो वेदपृष्ठाः तया मदन्दसुधमाद्येषु वयज्ञस्यामपदयोरयेण वैश्वानरो रश्मिभिर्मा पुनातो पादप्राणेन शिरोमयो भूः या वा पृथिवे पयसा पयोभिः ऋतावरे यज्ञये मा पुनीताम् बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षे पुनाहिमाम् येन देवा अपुनत येनापो दिव्यङ्गजः तेन दिव्येन ब्रह्मणा इदम् ब्रह्म पुनीमहे कः पावमानेरध्येते ऋषिभिः संहृतगुंसम् सर्वगुं सपोतमस्नाते स्वदितम् मातरिष्वनाम् पावमानेर्यो अध्येते ऋषिभिः संहृतगुंसम् तस्मै सरस्वते दुहे क्षीरगुं सर्पर्मदोदकम् पावमाने स्वस्तयनेः सुदुर्घाधिपयस्वतेः ऋषिभिः संहृतो रसः ब्राह्मणे समृतगम् हितम् पावमानेर्दिशन्तु नः इमल्लोकमधो अमम् कामान् समर्थयन्तु नः देवैर्देवैः समाभृताः पावमाने स्वस्तयनेः सुदुर्घाधिघृतस्तुतः ऋषिभिः संहृतो रसः ब्राह्मणे समृतगम् हितम् येन देवा पवित्रेण आत्मानम् पुनदे सदा तेन सहस्रधारेण पावमान्य पुनन्तु मा प्राजापत्यम् पवित्रम् सदोद्यामगुम् हिरण्मयम् तेन ब्रह्मविदो वयम् भूतम् ब्रह्म पुनीमहे इन्द्रस्वनेते सह मा पुनातो सोमस्वस्त्यावरुणः समेज्या यमो राजा प्रवृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातो भूर्भुवस्सुवः तच्छंयोरोवृणेमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जगातु भेषजम् सन्नोऽस्तद्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। बाहुभ्याम् भोष्णहस्ताभ्याम् आददे नारे रसे युञ्जते मन उत युञ्जते धियो विप्रा विप्रस्य बृहतो विपश्चितः यहोत्रा दध्यवयुना विदगयन्महे देवस्य सवेतः परिष्टुतिः देवेद्या वा पृथिवी मखस्य वा मध्यशिरोराध्यासम् देवयजन पृथिव्याः मखायत्वा मखस्य त्वा शीर्ष्णे देव्यो वम्रियो भूतस्य प्रथमजा मखस्य ओद्यशिरोराध्यासम् देवयजन पृथिव्याः मखायत्वा मखस्य त्वा शेष्णे यत्यग्रासेर्मखस्य देव्यशिरोराध्यासम् देवयजन पृथिव्याः मखायत्वा मखस्य त्वा शेर्ष्णे इन्द्रस्यौजस्थमखस्य वोद्यशिरो स्वाध्यासम् देवयजन पृथिव्याः
मखाय त्वा मखस्य त्वा शीर्ष्ण मखाय त्वा मखस्य त्वा शीर्ष्ण मखाय त्वा मखस्य त्वा शीर्ष्ण प्रैतो ब्रह्माणस्पतिः प्रदेव्येत सोऽनृता अच्छा वीरन्नर्यं पङ्क्तिराध्वसं देवा यज्ञन्नायन्तु नः मखाय त्वा मखस्य त्वा शीर्ष्ण मखाय त्वा मखस्य त्वा शीर्ष्ण मखाय त्वा मखस्य त्वा शीर्ष्ण मखस्य शिरोसे मखाय त्वा मखस्य त्वा शीर्ष्ण मखस्य शिरोसे मखाय त्वा मखस्य त्वा शीर्ष्ण मखस्य शिरोसे मखाय त्वा मखस्य त्वा शीर्ष्ण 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 अश्वस्य त्वा वृष्णशक्नाधोपयामि देवयजन पृथिव्याः मखाय त्वा मखस्य त्वा शीर्ष्ण अश्वस्य त्वा वृष्णशक्नाधोपयामि देवयजन पृथिव्याः मखाय त्वा मखस्य त्वा शीर्ष्ण अश्वस्य त्वा वृष्णशक्नाधोपयामि देवयजन पृथिव्याः मखाय त्वा मखस्य त्वा शीर्ष्ण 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 ऋजवे त्वा साधवे त्वा सुकृत्यै त्वा मखाय त्वा मखस्य त्वा शीर्ष्ण मखाय त्वा मखस्य त्वा शीर्ष्ण मखाय त्वा मखस्य त्वा शीर्ष्ण यमाय त्वा मखाय त्वा सूर्यस्य त्वा तपसे देवस्त्वा सविता मध्वा नक्त्वा पृथिव्या सज्ञस्पृशस्पाये अर्चिरासे शोचिरासे तपोसे अनाधृष्टा पुरस्तादग्नेराधिपत्य आयुर्मेधाः पुत्रवते दक्षिणद इन्द्र स्याधिपत्ये प्रजां मेधाः सुषदा पश्चाद्देवस्य सवितुराधिपत्ये चक्षुर्मेधा आश्रोतिरुत्तरतो धातुराधिपत्ये वायस्पोषं मेधोः विधृतिरुपरिष्टात् बृहस्पतेराधिपत्य ओजो मेधा विश्वाभ्यो मानाष्ट्रभ्यस्पाहि मनोरश्वासे स्वाहा मरुद्भ्यः परिश्रेयस्व दिवसज्ञस्पृशस्पाहि माधो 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 गर्भो देवानां पितामहादीनां पतिः प्रजानां संदेवो देवेन सवित्रा गतसग्ग सूर्ये न रोचते समग्निरग्निना गतसन्दैवेन सवित्रा सग्ग सूर्येण रोचष्टा स्वाहा समग्नस्तपसा गतसन्दैव्येन सवित्रा सग्ग सूर्येण रोरुचता धर्ता दिवो विभाति तपसः पृथिव्यां धर्ता
देवो देवानाममर्त्यस्तपोजाः वाचमस्मेन यच्छद वायुवम् अपश्यं गोपमने पद्यमानमाच पराज पथिभिश्चरन्तम् ससध्वे सविशो चेर्वसान आवरे वर्ति भुवनेष्वन्तः विश्वासां भुवां पदे विश्वस्य मनसस्पते विश्वस्य वचसस्पते सर्वस्य वचसस्पते देवश्रुत्वं देवघर्मदेवो देवान् पाह्यत्र प्रावीरणो वान् देववीतये मधुमाधेभ्यां मधुमाधोचेभ्यां हृदय त्वा मनसे त्वा दिवे त्वा सूर्याय त्वा ऊर्ध्वो अध्वरं दिवि देवेषु धेहि पितानो आसे पितानो बोधि नमस्ते अस्तु मामाहिज्ञसेः त्वष्ट्रमन्तस्त्वा सपेम पुत्रान् पशून्मयि धेह्यरिष्टाहग् सहपत्या भूयासम् अहः केतुना जुषताग् सुज्योतिर्ज्योतिषा स्वाहा रात्रः केतुना जुषताग् सुज्योतिर्ज्योतिषा स्वाहा देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णोहस्ताभ्यां पाददेदित्यैरास्नासि इळयेह्यदिदयेहि सरस्वत्येहि असावेह्यसावेह्यसावेहि अदित्यैरास्नासेन्द्रोण्या उष्णेषः पूषासे घर्माय देष्वा अश्वेभ्यां पिन्वस्व सरस्वत्यै पिन्वस्वेन्द्राय पिन्वस्व स्वाहेन्द्रवत् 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 यस्ते स्तनः शशयो यो मायो भोर्यो रत्नदा वसुविद्यत्सु दत्रः येन विश्वा पुष्यासि वार्याणि सरस्वतितमिह धातवेगः पूर्वन्तरिक्षमन्वेहि गायत्रं छन्दोऽसि त्रेष्टोभं छन्दोऽसि द्यावा पृथिवीभ्यां त्वा परिगृह्णाम्यन्तरिक्षेणोपयच्छामि इन्द्राश्विना मधुरसारघस्य घर्मं पात वसवो यजतवोट स्वाहा सूर्यस्य रश्मये वृष्टिवनाय समुद्राय त्वा वादाय स्वाहा शरीराय त्वा वादाय स्वाहा अनादृश्याय त्वा वादाय स्वाहा प्रदिदृश्याय त्वा वादाय स्वाहा अवस्य वे त्वा वादाय स्वाहा शिमिदाय त्वा वादाय स्वाहा इन्द्राय त्वा वसुमते
रुद्रवते स्वाहेन्द्राय त्वादित्यवते स्वाहा इंद्राय त्वाभिमादिघ्न स्वाहा सवित्रे त्वारभुमते भुमते वाजवते स्वाहा बृहस्पतये त्वा विश्वदेव्यावते स्वाहा यमाय त्वाङ्गेरस्वते पितृमते स्वाहा स्वाहा घर्माय स्वाहा घर्मः पितृ विश्व आशा दक्षिण तत्सर्वान् देवानायालिः स्वाहा कृतस्य धर्मस्य मधोः पिबदमश्विना विविधो इमै यज्ञमिमै यज्ञं विविधो स्वाहाग्नये यज्ञियाय संयजुर्भ्यः अश्विना धर्मं पातग्नहार्वा नमहर्दिवाभिः भूतिभिः चन्द्रायण नमो द्यावा पृथिवीभ्यः अपादामश्विना घर्ममनोद्यावा पृथिवी अमग्रसादाम् इहैव नादयस्वन्दो इषे पिन्वस्वोर्जे पिन्वस्वब्रह्मण पिन्वस्वक्षत्राय पिन्वस्वद्यावा पृथिवीभ्यां पिन्वस्व धर्मासे स्वधर्मामेन्यस्मे ब्रह्मणे धारय ब्रह्मा धारय क्षत्रं धारय विषं धारय स्वाहा पोष्णशरसे स्वाहा ग्रावभ्यः स्वाहा प्रजरवेभ्यः स्वाहा पितृभ्यः ऊर्ध्वबर्हिभ्यो धर्मपावभ्यः स्वाहा द्यावा पृथिवीभ्यः स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा रुद्राय रुद्रहोदये स्वाहा संज्योतिष ज्योतिः अह केतुना जुषताग्सुज्योतिर्ज्योतिष स्वाहा रात्रः केतुना जुषताग्सुज्योतिर्ज्योतिष स्वाहा मधुहुतमिन्द्रतमे अग्ना अश्याम ते देवघर्म नमस्ते अस्तु मामाहिज्ञसीः अभीमं महिमा देवं विप्रो बभूव सप्रथाः उत श्रवसा पृथिवीज्ञ सज्ञसेदस्व महा आसे रोचस्व देववीतामहा धूममग्न अर्षं मे येभ्य सृज प्रशस्तदर्शताम् याते घर्म दिव्या शुज्ञा गायत्र्याज्ञः व्यर्थान सात आप्यायतान् निष्ट्यायतान् तस्यै ते स्वाहा याते घर्मान्तरिक्षशुज्ञात्रष्टभ्याग्नेऽध्रे सात आप्यायतान् निष्ट्यायतान् तस्यै ते स्वाहा याते घर्म पृथिव्याज्ञ शुज्ञा जगत्याज्ञ सदस्य
साद आप्यायतान् निष्ट्यायतान् तस्यैते स्वाहा क्षत्रस्य त्वा परस्पाय ब्रह्माणस्तन्वं पाहि ऋषस्त्वा धर्माणा वयमनुक्रामामसु पिताय नव्यसे चतस्रक्तर्नाभ अर्वतस्य सप्रथाः नो विश्वायुः सप्रथाः नः सर्वायुः सप्रथाः अपद्वेषो अपः परोऽन्यव्रतस्य षष्ठिमा घर्मैतत्ते पुरेशन्ते न वर्धस्व चाजप्यायस्व वर्धिषीमहे च वयमाचप्यासिषीमहे अचक्रदद्वृषा हरर्महान् मित्रो न दर्शतः सज्ञसौर्येण दिद्युददुदधर्निधिः सुमेत्रिया न आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तो योऽस्मान् वेट्टियं च वयं विष्मः त्वद्वयं तमसस्परेष्वः पश्यन्त उत्तरम् देवं देवत्रासौर्यमगन्मज्योतिरुत्तमम् यथोऽस्य धिषीमहे समिदसि तेजोऽसि तेजो मयेद्धेहि यावदेद्यावा पृथिवी यावच्च सप्त सिन्धवो वितस्थिरे तावन्तमिन्द्रते ग्रहमोर्जा गृह्णाम्यक्षेतं मये गृह्णाम्यक्षेतम् मयेत्यदिन्द्रियं बृहन्मये दक्षो मये क्रतोः घर्मस्त्रिषु विराजति विराजा ज्योतिष सह ब्रह्मणा तेजसा सह पयसोरेत आभृतं तस्य दोहमषि मह्युत्तरमुत्तराग्समाम् सम्रक्रते दक्षस्य ते सुषुम्नस्याते सुषुम्नाग्निहुतः इन्द्रापेतस्य प्रजापते भक्षितस्य मधुमत उपाहोत उपाहोतस्य भक्षयामि स्वाहा प्राणेभ्यः साधिपतिकेभ्यः पृथिव्यै स्वाहाग्नये स्वाहान्तरिक्षाय स्वाहा वायवे स्वाहा दिवे स्वाहा सूर्याय स्वाहा दिग्भ्यः स्वाहा चन्द्राय स्वाहा नक्षत्रेभ्यः स्वाहाभ्यः स्वाहा
वरुणाय स्वाहा नाभ्ये स्वाहा पूताय स्वाहा वाचे स्वाहा प्राणाय स्वाहा प्राणाय स्वाहा चक्षुषे स्वाहा चक्षुषे स्वाहा श्रोत्राय स्वाहा श्रोत्राय स्वाहा मनसः काममागोतिं वचः सत्यमशिया पशूनाज्ञरूपमन्नस्य रसो यशश्रेष्ठ यतां मयि स्वाहा प्रजापतिः सम्भ्रियमाणः सम्राट् सम्भृतो वैश्वदेवः सज्ञसन्नो घर्मः प्रवृत्तस्तेज उद्यत आश्विनः पयस्य नीयमाने पूषा विष्यन्दमाने मारुतः पथन् मैत्रशरसि सन्तायमाने वायव्यो आह्रियमान आग्नेयो हूयमान वाग्भुतः सविता प्रथमहन्नग्निर्द्वितीये वायुस्तृतीय आदित्यश्चतुर्थे चन्द्रमाः पञ्चम ऋतुः षष्ठे मरुतः सप्तमे बृहस्पतिरष्टमे मित्रो नवमे वरुणो दशम इन्द्र एकादशे विश्वे देवा द्वादश उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सासह्वाग्रश्चाभियुग्वा च विक्षिप स्वाहा अग्निज्ञहृदयेन शनिज्ञहृदयोग्रेण पशुपतिं कृत्स्नहृदयेन भवै यक्ष्णा सर्वं मदस्नाभ्यामेशानं मन्युना महादेवमन्तः परशव्येनोग्रं देवं वनिष्ठुना वसिष्ठः नो शृङ्गेन कोश्याभ्याम् उग्रं लोहितेन मित्रज्ञसौव्रत्येन रुद्रं दौर्व्रत्येनेन्द्रं प्रक्रीलेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठ्यज्ञ रुद्रस्यान्तः पार्श्वं महादेवस्य यकृच्छर्वस्य वनिष्ठः पशुपतेः पुरेतत् लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेधसे स्वाहा मेधसे स्वाहा मागसेभ्यः स्वाहा मागसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्थभ्यः स्वाहा स्थभ्यः स्वाहा मज्जभ्यः स्वाहा मज्जभ्यः स्वाहा वेदसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संयासाय स्वाहा वियासाय स्वाहा अध्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा निष्कृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेषजाय स्वाहा
यमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यः स्वाहा दोषगाय बृहद्गाय जुमध्येः आधर्वणस्य हि देवं साभितारम् तमस्ति हि यो अन्तस्सिन्धो सूरुः सत्यस्य युवा नमद्रो घवाचं सुसेवम् सखा नो देवः साभिता सा आविशदमृता निभूरि उभे सुष्टुति सुगाता वे इन्द्रा आय सोमा मृत्विजः सुनोता च धावता स्तोतुर्यो वच शृणवद्भवञ्च मे आयं विशन्तीन्दावो वयो न वृक्षमन्धासः विरप्सन् विमृधो जिहिरक्षस्विनीः सुनोता सोमपाप्ने सोममिन्द्राय वज्रिणे युवाजे देशा नस्तपूरुष्टुतः पातन्ना इन्द्रापूषणादीति पान्तु मरुताः अपान्नपाच्छिन्धवः न पातु नो विष्णु रोदाद्योः पातान्नो पृथिवी अभिष्टाये पातग्रावः पातु सोमो नो अम्हासः पातु नो देवी सुभगा सरस्वती पात्वग्निस्थिवा ये अस्य पायवाः पातान्नो देवास्विना सुभस्पति उषासा नक्तोतना उरुष्यताम् अपान्नपादविकृतिगयस्तचिद्देवत्वस्तर्वर्धया सर्वदा आतये त्वष्टा मे दैव्यं वचः पर्जन्योः ब्रह्माणस्पतिः पुत्रैर्भ्रातृभिरदितुर्नुपातु नो दुष्टरं त्रायामाढं सहाः अंशो भगो वरुणो भित्रो अर्यमादीति पान्तु मरुताः अपदस्य द्वेषो अगमेदभिकृतो यावयच्छत्रुमन्तीतं धिये समस्विनः प्रावातन्नवरुष्याणा उरुज्मन्न प्रायुच्छन् द्यौ औष्पितर्यावयादुच्छुनाय उदेनमुत्तरन्नयाग्ने घृतेन आहुता समेनं वर्चासास्तु च प्रजजा च बहुङ्क्रोधीम् इन्द्रेमं प्रातरं क्रोध च जातानामसद्वसी रायस्फोटेन संसृज जीवाता वे जरसेन या यस्या कृण्मो हविर्गृहे तमग्ने वर्धया त्वं तस्मै सोमो अधिप्रवदयं च ब्रह्माणस्पतिः योऽस्मान् ब्रह्मणस्पते देवो अभिमन्याते सर्वं तन्वन्धयासि मे इजामानाय सुन्भते यो नः सोमसंसुनो दुष्टं स आदिदे सति वज्रेणास्य मुखे एजहितं पिष्टो अपायते यो नः सोमाभिता सा तिसनाभिर्यश्च निष्ट्याः अपतस्य बलन्तिरमहीवद्योर्वाधत्मना एना सोमादेति पथा मित्राभायं च द्रुहाः तेनानो वसागाहि एना सोमसा हंजासूरान् रन्धया आसिनः तेना नो अधिवोचताम् एना देवा असुराणामोजां सवृणीध्वं तेना नः शर्मा यच्छताम् यथा वृक्षल्यपूजा समन्तं पारिषस्वजे एवा परिष्वजस्तमां यधामां कामिन्यसो यधावन्नापागा असाः यथेमेद्या वा पृथिवी सद्यः पर्येत सूर्याः एवा पर्ये एमिते मनो यधामां कामिन्यसो यधावन्नापागा असाः यथा सुपर्ण प्रपतन् पक्षो निहन्ति भूम्या एवा निहन्मिते मनो यथा मां कामिन्यसो यधावन्नापागा असाः वाञ्छामे तन्वाहं पादौ वाञ्छाक्ष्यो वाञ्छा सख्यो अक्ष्यो वृषण्यञ्चाक्येषामान्ते कामे न दुष्यन्तु मम त्वादोषनिस्त्रिषं कृणोमि हृदयस्त्रिषं यधामभक्रताव सोममा चित्तमुपायासि यासां नाभिरारेहाणं हृदि सम्पनानं घृतं गावो घृतस्या मातरो मुं संवानयन्तु मे पृथिव्यै श्रोत्राय वनस्पतिभ्योऽग्नये स्वाहा प्राणाय अन्तरिक्षाय वयोभ्यो वायवेधिपतये स्वाहा दिवे चक्षुषे नक्षत्रेभ्यः सूर्याधिपतये स्वाहा समीमस्वत्थ आरूढस्तत्रापं सुवानं घृतं तद्वै पुत्रस्तवेदानं तत्प्रजापातिरब्रवीत्
प्रजापादरणो मतिस्थिने भाल्याचे क्लपत् त्रैटोऽयमन्यत्र दधत्वमां समुदधतिह परिद्यामि भसूर्यो हि एनां जनीमागमम् रात्रि जगादिवाण्यध्वंसात् तेना आते वारये विषम् मध्वा आवृञ्जे नद्याः पर्वता गिरजो मधुपरश्नेसि बालासमास्ते अस्तु संहृदे नमो देववधेभ्यो नमो राजवधेभ्यः अधो ये विश्यानां वधास्तेभ्यो मृत्यो नमोऽस्तु ते नमस्ते अधिभागाय पराभागाय ते नमः सुमत्ये मृत्यो ते नमो दुर्मत्येता इदन्नमः नमस्ते यातधानेभ्यो नमस्ते भेषजेभ्यः नमस्ते मृत्यो मूलेभ्यो ब्राह्मणेभ्यः इदन्नमः अस्थिस्त्रं संपारस्त्रं समास्थितं हृदयामयम् बलासं सर्वं नाशयाङ्गे स्थायश्च पर्वासु निर्बलासं बलासिनाः क्षिणोमि मुष्करं जाथा चिनद्यस्य बन्धानं एव निर्बालासेतप्रपाता सङ्गस्य सुको जाथा अधो इडा इव हायनो भद्राख्यवीरः उत्तमो अस्योटाधीनां तव वृक्षा उपस्तयाः उपस्थिरस्तु सोऽस्माकं जो अस्माउ आभिदासाते सबन्धुश्चाता बन्धुश्च जो अस्माउ आभिदासाते तेषां सा वृक्षाणां विवाहं भूजासमुत्तमः यथा सोम ओषाधीनामुत्तमो हविषाङ्कृतः तलासा वृक्षाणां विवाहं भूयासमुत्तमः आवायो अनावयो रसस्त उग्र आवयो आते एकरम्भमद्मसि विहक्लो नामाते पिता मदावाते नामाते माता सहेनत्वमासयस्त्वमात्मानमावायः सौवेलिके वे एलया वाजमै एलव एलजेत् बभ्रुश्च बभ्रुकर्णश्चापे हिनिराला अलसाला आसिपूर्वा आशिलाञ्जालाश्चुत्तारा नीलागलसाला यथेयं पृथिवी महे भूतानां गर्भमा दधे वनस्पतिन एवाते एधेतां गर्भो अनुसूतं सवेतवे यथेयं पृथिवी भेधाधार पर्वतान् गिरेन् एवाते एधेतां गर्भो अनुसूतं सवेतवे यथेयं पृथिवी महेधाधार विश्चेतं जगात् एवाते एधेतां गर्भो अनुसूतं सवेतवे ॐ श्रेयो वसेय आयत् सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भान् ज्योतिष्मागुस्तेजस्वानादपग्गुस्पनभितपन्ने शोभनः शोभमानः कल्याणः
నలుగడ ముసి ముసి నవ్వులివి నలుగడ ముసి ముసి నవ్వులివి కందువ మినిచ్చ కళ్యాణమునకు అందములాయను అదననివి అందములాయను అదననివి అందములాయను అదననివి అందములాయను అదననివి తామర శేషలు తలకొని మీకును మోము మోమురయు ముద్దులివి తామర శేషలు తలకొని మీకును మోము మోమురయు ముద్దులివి మోము మోమురయు ముద్దులివి సేమంతి శేషలు చెలియకు నీకును సేమంతి శేషలు చెలియకు నీకును చేమిరి గోళ చెనకులివి చేమిరి గోళ జనకులివి చేమిరి గోళ జనకులివి కందువ మినిచ్చ కళ్యాణమునకు అందములాయను అదననివి అందములాయను అదననివి అందములాయను అదననివి అందములాయను అదననివి ఆ ఆ సంపెంగ శేషలు సమరతి నీకును ముంపుల ఊర్పుల మూకలివి సంపెంగ శేషలు సమరతి నీకును ముంపుల ఊర్పుల మూకలివి ముంపుల ఊర్పుల మూకలివి ఇంపుల శ్రీ వెంకటేశ చలిగలసి ఇంపుల శ్రీ వెంకటేశ చలిగలసి సంపద తేలితి తనవులివి సంపద తేలితి చనబులివి సంపద తేలితి చనబులివి కందువ మినిచ్చ కళ్యాణమునకు అందములాయను అదననివి
शमीमस्वत्थ आरूढस्तत्राप्सुवानं कृतं तद्वै पुत्रस्य वेदानन्तस्त्रीष्वाभारामसि पुंसि वैरेतो भवति तस्त्रिया मनोषिच्यते तद्वै पुत्रस्य वेदानन्तत्प्रजापातिरब्रवीत् प्रजापातिरणो मतिस्थिनि वाल्याचीक्लवत् स्त्रेषु ऊयमन्यत्र दधत्पुमां समुदधदिह परिद्यामि वसूर्यो हि एनां जनीमागमं रात्रि जगादिवान्यध्वंसात् तेना ते वारये विषं मध्वा अपृञ्चे नद्या पर्वाता गिरयो मधु मधुपर्ष्णीसि पालासमास्ने अस्तु संहृते नमो देववधेभ्यो नमो राजवधेभ्यः अधो ये विश्यानां वधास्तेभ्यो मृत्यो नमोऽस्तु ते नमस्ते अधिवाकाय परावाकाय ते नमः सुमत्ये मृत्यो ते नमो दुर्मत्येता इदं नमः अस्थिस्रं संपारस्रं समास्थितं हृदयामय इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पागुं सुरे ॐ पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अधो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा जयलक्ष्मी वरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा పసనైన మీగడ పాలజల నిధిలోని పసనైన మీగడ పాలజల నిధిలోని పసనైన మీగడ మేలిమి తామిరలోని మిన్సువాసన పసనైన మీగడ మేలిమి తామెరలోని మిన్సువాసన నీలవర్ణునురముపై నిండి
సంగ్రామ వీరలక్ష్మి ప్రియురాలవై హరికి బెరసితివమ్మా. ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद, प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।